अस्तु, नमो नमः। सम्यक् खलोः 44th प्रसङ्ग चतुश्चत्वारिंश प्रसङ्गस्य सुस्वागतम्। अद्य यजुर्वेद उपाकर्मा ऋग्वेद उपाकर्मा अपि अस्ति शुक्लपक्षपूर्णिमा दिने। श्वः मन्त्रजपम् अस्ति। अतः यदि केचन जनाः रक्षाबन्धन अपि अद्य एव रुचिता एकनिमिषम्। नमो नमः रुचिता महोदय, श्रूयते वा? नमो नमः। महोदय, प्रायशः भवती प्रथमवारम् आगच्छति खलु? आम्, अद्य मम प्रथमवारम्। अस्तु, भवती किञ्चित् स्वपरिचयं दातुं शक्नोति किम्? मम नाम रुचिका। अहं तान्त्रिक अभियन्ती अस्मि। इंजिनियर् साफ्ट्वेर् इंजिनियर्। कुत्र वसति? अहं बेङ्गलूरुनगरे JP नगरमध्ये ओ, वसामि। अस्तु। कथं सम्यक् खलु विषये ज्ञातवती? काव्या भगिनी ओ लिङ्क् काव्या महोदय, शेर् धन्योऽस्मि काव्या महोदय। अस्तु अस्तु, धन्योऽस्मि महोदय। अग्रे गच्छामः। अद्य कार्यसूच्यां किं किम् अस्ति इत्युक्ते चित्रस्य वर्णनं कुरु। अत्र केचन चित्राणि सन्ति, तदुपरि वाक्यं रचनीयम्। अस्तु, तदनन्तरं नमिता महोदय किञ्चित् वक्तुम् इच्छति, तदपि वयं सर्वे श्रुत्वा तदनन्तरं प्रहेलिका प्रयासं कुर्मः। सम्भाषण अभ्यास स्थाने वयं किं कुर्मः इत्युक्ते अहं प्रश्नः पृच्छामि, तदुपरि चिन्तनं कृत्वा उत्तरं दातव्यम्। अन्तिमे मार्जालस्य मुखं दृष्टं नाम पुस्तकमस्ति। तत्र बहु लघु रूपकाणि सन्ति। रूपकाणि इत्युक्ते वयं नाटकम् इति वयं जानीमः, परन्तु किञ्चित् व्यत्यासः अस्ति। रूपकाणि भिन्नः, नाटकं भिन्नः। रूपकं नाटकम्, एतत् सर्वं रूपकाणि। तत् तावदेव। यदि अन्य कोऽपि प्रस्तुतिं कर्तुम् इच्छति चेत् तदपि कर्तुं शक्नुमः। तर्हि आरम्भं कुर्मः। चित्रस्य वर्णनं कुरु। एकं चित्रं चिनोतु, तस्मिन् विषये 3 वाक्यानि रचयित्वा अन्यजनान् अवसरं परिणामयतु अथवा समर्पयतु। कः प्रथमं गन्तुम् इच्छति? नमिता महोदय। अहं चित्रस्य उपरि अहं वदामि। अस्मिन् चित्रे द्वौ जनौ स्तः भ्राता भगिनी च। रक्षाबन्धन अस्ति। ओके, द्विवचन कष्टम् अस्ति। भ्राता भगिनी च आनन्दे उपविशन्ति, वार्तालापं कुर्वन्ति च। उपविशतः पठति, पठतः, पठन्ति। ओके, उपविशतः
आनन्दे उपविशतः वार्तालापं कुर्वन्तः कुरुतः, करोति, कुरुतः, कुर्वन्ति। ओके ओके समीचीनं। ओके धन्योऽस्मि नमिता महोदय। नमो नमः राहुल महोदय, कथमस्ति भवान्? अहं सम्यक् अस्मि, भवान् कथम् अस्ति? अहमपि सम्यक् अस्मि। भवान् प्रयासं कर्तुम् इच्छति वा? चतुर्थी चतुर्थ चित्रं चित्रं स्वीकरोमि। अस्तु। एतस्मिन् चित्रे त्रीणि श्वानाः सन्ति। द्वौ श्वानौ क्रीडतः द्वौ क्रीडतः श्वानौ क्रीडितः। एकं कुक्कुरः दुःखं looks sad. It looks sad. Yeah. Dukkham. It seems so. Okay, you want to say it seems so. दुःखे अस्ति। प्रतीतः भासते. You can say भासते. दुःखितः इति भासते। एकं कुक्कुरः। एकनिमिषं। कुक्कुरः पुल्लिङ्ग् अस्ति, अतः एकः कुक्कुरः वक्तुं शक्यते। तथैव त्रयः कुक्कुराः, त्रयः श्वानाः, त्रीणि यदि वक्तुम् इच्छति चेत् नपुंसकलिङ्गे यदि शब्दः अस्ति तत्र उपयोगं कर्तुं शक्यते। धन्यवादः। दुःखितः भासते। ओके, तावदेव वा? तावदेव। अग्रे कः? अहं वदामि। काव्या महोदय। अहं द्वितीयचित्रस्य उपरि वदामि। अस्मिन् चित्रे एतत् उपकर्मस्य चित्रमेव इति भासते। अस्मिन् दिने उपकर्मः इत्युक्ते प्रारम्भम् इति ट्रान्स्लेशन् अस्ति, अनुवादः अस्ति। अस्मिन् दिने श्रावणमासस्य शुक्लपक्षस्य पूर्णिमादिने यदा श्रवणनक्षत्रम् अस्ति तद्दिने ऋग् उपकर्मः भविष्यति, तथा यजुर् उपकर्मः अपि भविष्यति। किन्तु ऋग् उपकर्मः मुख्यतः श्रवणनक्षत्रदिने एव भविष्यति। यजुरुपकर्मः शुक्लपक्षस्य पूर्णिमादिने भविष्यति। साम उपकर्मः अपि अस्ति। साम वेदजनाः फॉलो करिष्यन्ति, अनुसरन्ति। ते भाद्रपदमासस्य पञ्चमी शुक्लपक्षस्य पञ्चमी दिने उपकर्मः आचरणं करिष्यन्ति। अति उत्तमं काव्या महोदय। रुचिता महोदय। अहं तृतीयचित्र प्रयत्नं करोमि। अस्तु। एकः स्त्री पद्मासन स्थित्य ध्यानं करोति। तस्य पृष्ठतः हरितः सस्यानि नपुंसकलिङ्गे सस्यानि अस्ति, सन्ति। सा आरोग्यं अनुभूयति वा? for good health she is आरोग्यार्थं ध्यानं करोति।
अस्तु, अति उत्तमम्। धन्योऽस्मि। अग्रे गच्छामः। हा, नमितायाः ओ क्षम्यताम्, अत्र दोषः अस्ति। चिन्ता मास्तु। ओ क्षम्यताम्, श्रीमती नमिता। हा। ओके, सर्वेभ्यः नमस्ते। अहं किञ्चित् विषये वक्तुम् इच्छामि। तद् विषयः किम् अहं वदामि। मङ्कुतिम्मन कग्गा इति नाम साहित्यम् अस्ति। अहं मम स्क्रीन् शेर् करोमि। हा, करोतु। न शक्नोति किम्? अहं करोमि। अस्तु। भवन्तः सीन् इस् इट्स् विजिबल्? हा, दृश्यते नमिता महोदय। ओके, अहम् आरम्भं करोमि। मङ्कुतिम्मन कग्गा भारतीय संस्कृत्यां साहित्यम् अतीव महत्वपूर्णम् अस्ति। अधुना अहं सर्वेषां कृते साहित्यतः एकं रोचकं विषयं वक्तुम् इच्छामि। एषः विषयः डी.वी. गुण्डप्पस्य मङ्कुतिम्मन कग्गा इति नाम पुस्तकतः अस्ति। एकं मुक्तकं means it's like one stanza or one shloka or one stanza. Ekam muktakam aham chitva, that is like select. Aham chitva tasya vishleshanam karomi. I will analyze. एतस्य पुस्तकस्य साहित्यं तु अतीव उत्तमम् अस्ति। मङ्कुतिम्मन कग्गा कन्नड भगवद्गीता इति प्रसिद्धः अस्ति। आगच्छतु, अधुना 200 मुक्तकं शृण्मः। 200 composition. This is the composition. अहं गीतं गीयन्ते, परन्तु okay, you want to say to sing, no? I will show by singing. अहं प्रदर्शनं करोमि। Okay. ಹೊಟ್ಟೆಯೊಂದರರಗಳಿ ಸಾಲದೆಂದೇನೋ ವಿಧಿ, ಹೊಟ್ಟೆ ಕಿಚ್ಚಿನ ಕಿಡಿಯ ನೆಟ್ಟಿಹನು ನರರೋಳ್, ಹೊಟ್ಟೆ ತುಂಬಿದ ತೋಳ ಮಲಗೀತು ನೀಂಪೆರರ ದಿಟ್ಟಿಸುತ ಕರುಬುವೆಯೋ ಮಂಕುತಿಮ್ಮ ಮಂಕುತಿಮ್ಮ ಮಂಕುತಿಮ್ಮ. एषः मुक्तकः हळे कन्नड इति अस्मिन् भाषे अस्ति। ओके, नौ द एक्सप्लेनेशन। एषः मुक्तकः मत्सर विषये अस्ति। मत्सर मीन्स जलसी। मत्सरः अरिषड्वर्गेषु एकः अस्ति। काम, क्रोध, लोभ, मोह, मद, मत्सर इत्येते। मनुष्यः स्वजीवने कीर्तिं प्राप्तवान् अपि तर्हि तस्य कृते मत्सरः स्वभावः अस्ति चेत् समाजः सम्मानं न ददाति। मनुष्यः सम्पूर्ण जीवनं तस्य स्व उदर भरणे कालं यापयति। भवन्तः सर्वे इदं लोकोक्तिं श्रुतवन्तः खलु, उदरनिमित्तं बहुकृतवेषम्। मनुष्यः तस्य उदर भरणार्थं परिश्रमं करोति। तेन सह भगवान् उदरे मत्सर बीजमपि स्थापितवान्। So along with so man works very hard to fill his belly. Along with that, God has placed the spark of jealousy also in his belly. वृकः एकः भयंकरः पशुः अस्ति। वृकः means wolf. सः सुलभरूपेण सन्तुष्टः न भवति, परन्तु तस्य उदरं पूर्णं भवति चेत् सः स्वपिति। परन्तु मनुष्यः सः कदापि न सन्तुष्टः भवति। सः अन्यैः जनैः सह तुलनां करोति। अन्यजनानां प्रगतिं दृष्ट्वा मत्सरम् अनुभवं करोति। यत् मम समीपे
तानि वस्तूनि न सन्ति यानि अन्यजनानां समीपे सन्ति तदा तस्य अधोगतिः भवति। अतः मत्सरं कदापि न करणीयम्। आरोग्यकरस्पर्धां दट् मीन्स् हेल्ति काम्पिटिशन् अनुसरणीयम्। तदा सर्वथा प्रगतिः भवति। धन्यवादः। अति उत्तमम्। धन्योऽस्मि नमिता अहं किञ्चित् वक्तुम् इच्छामि। अहं ट्रान्स्लेट् कृतवती फ्रॉम् अनुवादं इंग्लिश कृतवती। आङ्ग्लभाषायां भाषायात् आङ्ग्लभाषायाः भाषायाः ट्रान्स्लेट् अनुवादं कृतवती। अहं मम माता कृते धन्यवादं वक्तुम् इच्छामि बिकास् यतः सा संस्कृतशिक्षिका अस्ति। या सो सा भगवद्गीता अपि शिक्षयति, ललितासहस्रनाम शिक्षयति, विष्णुसहस्रनामं वित् मीनिंग शिक्षयति। सा मम हेल्प सहायं दत्तवती। सो आई वुड लाइक टू थैंक हर आल्सो। अस्तु। यदि सा अपि आगन्तुम् इच्छति चेत् कृपया मे बी अग्रिमवासरे अहं इन्वैट् करोमि। यदि सा किञ्चित् यथा भवती अपि मुष्टिकः मुष्टकः वा न मुक्तकः सापि यदि किञ्चित् प्रेषयितुम् अथवा प्रदर्शयितुम् इच्छति चेत् सा अपि कर्तुं शक्यते। ओके ओके, अहं तां वदिष्यामि। अस्तु, अधुना स्क्रीन् शेर् समापयतु कृपया। मम दृश्यते। अस्तु, मम पुटं दृश्यते, अतः वयम् अग्रे गच्छामः। मम प्रहेलिका शृणु। सानुजः काननं गत्वा यातुधानान् जघान कः। मध्ये वर्णत्रयं दत्त्वा रावणः कीदृशो वद। अवगतं वा? न, जगान मीन्स् किम्? यातुधान इत्युक्ते किं जानाति किम्? न न न। यातुधान इत्युक्ते राक्षस इव। जगानः, एकनिमिषम्। स अनुजः क, सो एषः कः? अनुजः अनुजेन सह वनं गत्वा असुरान् मारयति खलु? स एषः कः? रामः। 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 मध्ये, अस्मिन् शब्दस्य मध्ये वर्णत्रयं दत्त्वा रावणस्य स्वभावं कीदृशो इति वद। अवगतम्? न, वर्णत्रयं रामः प्रथम शब्द वयं अन्वेषणं कृतवन्तः, रामः इति। रामः शब्दस्य मध्ये वर्णत्रयं योजनीयं। तस्मात् रावणस्य स्वभावः कीदृशः इति वक्तुं शक्यते। शब्दः कः? शब्दः किम्? शब्दं किं? सॉरी, क्षम्यताम्। Oh, someone wants to join. एकनिमिषम्।
नमो नमः मालती महोदय। श्रूयते वा? नमो नमः। नमो नमः। प्रहेलिका अहं पुनः वदामि, भवती जानाति किं, गतवासरे भवती शीघ्रमेव उत्तरं उक्तवती। सानुजः काननं गत्वा यातु धानान् जघान् कः, मध्ये वर्णत्रयं दत्त्वा रावणः कीदृशो वद। सानुजः इत्युक्ते अनुजेन सह कः वनं गत्वा यातु धान् इत्युक्ते असुरान्। रुचिता महोदय, काव्या महोदय, राहुल महोदय। राम इति। रामः, परन्तु द्वितीय स्टान्जा अस्ति खलु, द्वितीय भागे मध्ये वर्णत्रयं दत्त्वा रावणस्य स्वभावं कीदृशो इति वद। अहम् एकनिमिषं ददामि, तदनन्तरं उत्तरं वर्णत्रयम् इत्युक्ते 3 कलर्स न, so varna does not always mean color. Varna is division. So varna can also be khandas. So varna actually means division. So in the samaja case, varna is division of classes. Varna can also be colors when it's referring to colors. Varna can also be in letters when it's referring to letters. So atra you think of akshara, or actually not akshara, it is it could be like ka is one varna, ku is another varna, like that. Avagatam? तत् बहु क्लिष्टमस्ति महोदय। अस्तु, अहम् उत्तरं वदामि वा? अस्तु, कृपया वदतु। रामः क्षसोत राक्षसोत्तमः। रावणः राक्षसोत्तमः स्वभावः। कीदृशो सः राक्षसोत्तमः? अति उत्तमम्। अस्तु, अग्रे गच्छामः। सम्भाषण अभ्यासः। भवता भवत्या दृष्टं कश्चन चलचित्रं वर्णयतु। आङ्ग्लभाषायाम् अथवा कन्नडभाषायाम् अथवा हिन्दीभाषायां किमपि। अहं पुनः एकनिमिषं ददामि। अहं वदामि वा? ओ अस्तु, वदतु। एतत् कन्नडभाषायाः चलनचित्रमस्ति। एतत् मम बहु बहु फेवरेट् चलनचित्रं। फेवरेट् इत्युक्ते रुचिकरं चलनचित्रमस्ति। किञ्चित् ओल्ड् अस्ति, किन्तु बहु सम्यक् अस्ति एतत् चलनचित्रं। तत् नाम बेळदिङ्गळवाले इति। अनन्त् नाग् इति एकः एक्टर् अस्ति, तस्य चलनचित्रम् एव एतत् चलनचित्रम्। एण्डमुरि वीरेन्द्रनाथ् इति एकः कथा स्टोरी टेलर्, रैटर्, लेखकः आम्, लेखकः अस्ति। तस्य पुस्तकम् अस्ति एकं, बेळदिङ्गळवाले इति। सः तेलुगु लेखकः अस्ति, किन्तु तदेव चित्वा एतत् चलनचित्रं कृतवन्तः। एतत् चलनचित्रं बहु सम्यक् अस्ति। ओहो, बायोग्राफी तः अस्ति वा? आम्, नास्ति, फिक्षन् एव अस्ति। ओहो, अस्तु। धन्योऽस्मि काव्य महोदय। कथा सर्वं वक्तुम् अहं न इच्छामि, स्पायिलर् भविष्यति। तावदेव, तथैव एव करणीयम्। अस्तु। अन्य कः?
नमिता महोदय। अहम् एकं चलचित्रं अर्धमेव दृष्टवती, परन्तु अहं वदिष्यामि तत् विषये। चलचित्रं नाम अस्ति तळैवी। कंगना रनौत जयललिता पात्रं धृतवती। सा अतीव बहु सम्यक् नटनं कृतवती। जयललितायाः जीवनं वयं उपरि उपरि एव जानीमः खलु, परन्तु चलचित्रं दृष्ट्वा वयं सर्वमेव ज्ञातवन्तः। हर स्ट्रगल, हर परिश्रमं करियर। अहं न जानामि करियर इत्युक्ते वृत्तिः, प्रोफेशन, वृत्तिः, एक्टिंग, नटनतः टू पॉलिटिक्स, हाउ कथं सा सर्वमपि फेस कृतवती। अतीव स्ट्रांग भूतवती। सो वेरी अप्रिशिएबल। अस्तु, धन्योऽस्मि नमिता महोदय। धन्यवादः। नमो नमः श्रवण महोदय, श्रूयते वा? श्रवण महोदय? अस्तु, नमस्कारं महोदय। नमो नमः। नमो नमः। अत्र भवता दृष्टं कश्चन चलचित्रं वर्णनीयं, परन्तु अहं किञ्चित् समयं ददामि। अन्य कोऽपि यदि अग्रे गन्तुम् इच्छति चेत् कृपया वदतु। ओके, अस्तु, अहं वदामि। अहं काकामुट्टे नाम तमिळ् चलचित्रम् उपरि किञ्चित् वक्तुम् इच्छामि। काकामुट्टे इत्युक्ते काकस्य अण्डः, परन्तु अस्मिन् चलचित्रे वास्तविकतया कथा अस्ति। बालकः यः नायकः अस्ति सः पिज्जा खादितुम् इच्छति। सः डोमिनोस् पिज्जा प्रायशः गत्वा तत्र आर्डर् प्लेस् कर्तुम् इच्छति, परन्तु धनं नास्ति। अतः सः खादितुं न शक्नोति। कथा तस्य उपरि एव लक्ष्यमस्ति, पिज्जा कथं सः खादितुं शक्नोति इति। परन्तु तन्मध्ये अन्य विषयानि अपि सन्ति, परन्तु तदहं वक्तुं न इच्छामि। परन्तु बहु रुचिकरम् अस्ति। यदि सबटाइटल उपयुज्य द्रष्टुं कोऽपि इच्छति चेत् कृपया करोतु। तदनन्तरं कथं भवान् अथवा भवती कथं अनुभवति इति अपि वदतु। तावदेव। अन्य कोऽपि वक्तुम् इच्छति वा? राहुल महोदय। अहं वदामि। अहं शिशुविहारे पठनं यदा शिशुविहारे पठनं करोति तदा तत् चित्रं दृष्टवान्। चलचित्रस्य नाम लेजेंड ऑफ प्रिंस राम। एतत् चित्रं कार्टून् नेट्वर्क् मध्ये
प्रसार प्रणाल्यां प्रसारणम् अभवत् वा? हा, कार्टून् नेट्वर्क् प्रणाल्यां प्रसारम् अभवत्। तस्य चित्रस्य कथा सर्वेभ्यः जानन्ति। चलचित्रस्य कौशलः अहं बहु रुचिकरम् अनुभवामि। हा, रुचिकरम् अनुभवामि। अस्तु, धन्योस्मि राहुल महोदय। अवशिष्टः कः? अहम् एक चलनचित्रं दृष्टवान्। नामः लैफ् इस् ब्यूटिफुल्। अहमपि दृष्टवान्। अस्तु। इति जीवनम् अतिसुन्दरम्। इटालियन् चलनचित्रम् अस्मि। इति बहु रोमाञ्चकम् आसीत्। Is it correct? Just correct me in case if I'm रोमाञ्चकः वा? अहं रोमाञ्चकः। इति चित्रं पितृ-पुत्र सम्बन्धचित्रम्। इति चित्रम् I'll tell in English. Maybe you can वयं सर्वे सहायं कुर्मः। अस्तु, वदतु। So the hero is a server in a hotel. He's a Jew, right? If I remember correctly. Yeah, he's a Jew and he's a server in hotel. सः Jew, तस्य जातिः Jew. Yehudi, you can say Yehudi, I think. Yehudi वा? Jew. Yehudi. Jude. So he works in a hotel as a server, and he fall in love with वितारकः अस्ति पाकशालायां। पाकशालायाम् एकः what is that server? वितारकः अस्ति। He fall in love with a rich girl, and she also likes him because of his humor and his honest and transparency and honest nature. She was about to get married by her classmate and in the same community, or some rich fellow. But she requests him to elope. I mean, she is ready to elope with this server, and he with everybody, when everybody were there in the celebration, he comes with a horse and he will take her in front of everyone. यथा भारतदेशे अपि सीरियल् मध्ये अस्ति। सो सः धनिकायाः पुत्रीं प्रेम्णी धनिकायाः प्रेम्णी भवति। सः तस्याः विवाहसमये अश्वः आरूढ्य तस्याः what is it? He takes her away, right? Basically. Yes, he takes her away. But it's not kidnap, so I'm trying to think. It's not kidnap. He directly come and then right. पलायनं. Right word. Palayanam. Yes, palayanam karoti. Astu. Palayanam asit. After some time, they settle in some place, and after some time they'll have one boy kid. Kinchit, not kinchit.
तदनन्तरं तदनन्तरं तस्मात् पूर्वं sorry not तस्मात् पूर्वं तस्मात् अनन्तरं तदनन्तरं एकः बालकः जन्मदिन जन्म what you call give they birth. have a child so you want to say they have a child no Yeah. so the good word would be अहमपि दृष्ट्वा वदामि बालकः अभवत् बालकः अभवत् no but I think there's a better way of saying it किञ्चित् समयानन्तरं एकः बालकः अभवत् just अभवत् okay then one day suddenly the Nazis from Germany they will attack. Jayate is the right word. So Germans will come and attack the town and they will take everybody in the town as a slaves to one place. There they will separate women and men. Okay. तदा प्रश्यातः not प्रश्या नाजी आक्रमणः कारणेन ते सर्वं कुटुम्बं कुटुम्बं छिन्नः भवति विच्छिन्नः भवति स्त्री सर्वे अन्य स्थाने what is it? It's a concentration camp, no? Yeah, it's one place where it's a kind of jail. It's a kind of jail. Okay, so let's use the word jail itself. Karagara. Okay. भिन्न भिन्न कारागृहे प्रेषितवन्तः अतः बालकः पिता एकस्थाने माता अन्यस्थाने अन्यस्थाने वसामि right wasami or vasate not vasami is when you are speaking vasati okay so then actually the story starts there father hides that they are in a jail life is beautiful अतः जीवनः अति सुन्दरम् अस्ति इति कथं प्रदर्शनं कथं चलचित्रं प्रदर्शयति चेत् पिता कथं तस्य बालकस्य वास्तविकतया सिचुएशन स्थिति किम इति न विना how should I say revealing without revealing the reality he will creates that fantasy world for him he creates a fantasy world to the kid that this is everything is like a reality show or some kind of game we are playing and he will try to keep that boy not to realize that they are in jail he will create everything around him with his tactics and he will try to keep him he will not try to realize that he is in a jail super everything is like a play so I will also try to frame this in Sanskritam after this session and Mahoday if you can also try that will be very good okay sure धन्यस्मि श्रवण Mahoday thank you maybe samaya अहं चावा चलचित्रं दृष्टवती बहु सम्यक् अस्ति संभाजी छावा अस्तु छावा इत्युक्ते सिंहस्य पुत्र संभाजी महाराज अस्य आत्मकथा अस्ति सर्वे पश्यन्तु
ओके अहमपि दृष्टवान्, बहु सम्यक् अभवत्, सम्यक् अस्ति, स्टिल् गुड्। राहुल महोदय उक्तवान् वा? उक्तवान्। अवशिष्टः रुचिता महोदय। अहं प्रयत्नं करोमि, अस्तु, मम संस्कृत फ्लुयेण्ट् नास्ति। मम संस्कृतमपि सम्यक् नास्ति, कोऽपि बाधः नास्ति। अहं गतसप्ताहे नेट्फ्लिक्स् मध्ये मिनिमलिस्टिक् इति एक डाक्युमेण्ट्री दृष्टवती, डाक्युमेण्ट्री चलनचित्रं दृष्टवती। एषः चलनचित्राणां सिम्पल् लैफ् सरलजीवनस्य लाभान् दर्शयति। सर्वजीवनस्य सरलजीवनस्य ओके, सिम्प्लिसिटि। अस्तु। तस्मात् चलनचित्रे अहं ज्ञातवती यत् हैप्पिनेस्, सुखं बहु सामग्र्याणां न भवति, किन्तु focusing on what's really important. How do you say that? Okay. जीवने किं आवश्यकम् अस्ति तदुपरि एव ध्यानं ददातु, ध्यानं दानीयम् एव वा? Jnanam is actually for this, no? Aim at, focus also is right over there. You want to see another word for focus? I'll check. Aham drishtva vadami. Focus. Avadhanam, pratiswaram. Avadhanam is simple and nice. Avadhanam is simple, but I like Kendrikaranam. Kendrikaranam, yeah, focus. Okay, sounds good. Can you do one thing? Till now, all the words we found out, can you put it in one place? So, aham Not prati. Till now. अधुना पर्यन्तं यत् किमपि अहं प्रेषितवान् आहत्य एकस्थाने। अस्तु, अहं प्रेषयामि महोदय। अस्तु, धन्योऽस्मि रुचिता महोदय। अधुना एकनिमिषम्। अहं पुनः शेर् करोमि। दृश्यते वा? अस्तु, 10 निमिषानि सन्ति खलु? अतः वयम् एकमेकं कृत्वा पात्रं स्वीकृत्य पठितुं शक्नुमः खलु? अत्र वैद्यरोगी सम्भाषणं। रोगी कः स्वीकर्तुम् इच्छति? वैद्यः कः? अहं रोगी चिनोमि। अस्तु, वैद्यः? अहम्। अस्तु, आरम्भं करोतु। अहो, महती दन्तवेदना अस्ति। उपविशतु, पश्यामि। मुखमुद्घाटयतु। इतोपि करोतु। न शक्नोमि तथा कर्तुं। भवतु, परिशील्य। एकः दन्तः नष्टः अस्ति, तं निष्कासयामि। मम भयं वैद्यमहोदय, अधिकां वेदनां न करोतु। चिन्ता मास्तु, किमपि न भवति। वैद्यः दन्तं निष्कासयति, रोगी उच्चैः आक्रोशं करोति।
पश्यतु भवतः दन्त तत्र पतित अस्ति। इदानीं रोगी। आम्, भवती वक्तुम् आवश्यकं। रोगी। महोदय, पर्याप्तं, वेदना सोढुं न शक्नोमि। भवतु कति रूप्यकाणि? 1000 रूप्यकाणि ददातु। किमर्थं तावत् धनम्? एकस्य दन्तस्य निमित्तं 1000 रूप्यकाणि वा? नैव महाशय, भवान् निष्कासनसमये बहु आक्रोशं कृतवान्। भवतः कारणतः बहिः उपविष्टः मम अन्ये सर्वे रोगिणः भीत्या पलायिताः। अतः तेषां धनमपि भवता एव दातव्यम्। एवं वा? बहु सम्यक् वैद्यः अस्ति। अस्तु, करव्यजनं वयं पूर्वमेव दृष्टवन्तः, अतः अहम् अग्रे गच्छामि। शिष्याः गुरु। रुचिता महोदय, भवती शिष्याः स्वीकर्तुं शक्नोति किम्? आम्। अस्तु, गुरुः कः? श्रवण महोदय? अहम्। नमिता महोदय। अस्तु, नमिता महोदय। अस्तु, वरुण महोदय। अग्रिम नाटके दशमसत्त्वमसि। प्रथमं दृश्यं कस्यचित् गुरोः आश्रमः। गुरुः उन्नतस्थाने उपविश्य ध्यानमग्नः अस्ति। 10 शिष्याः प्रविशन्ति। अस्तु, आचार्य नमो नमः। नेत्रे उन्मील्य, प्रियशिष्याः सर्वे आगताः किम्? आम् गुरो, वयं सर्वेपि आगताः। समीचीनम्। शिष्याः, अद्य अनध्ययनम् अस्ति। भवतां पाठः नास्ति। संतोषेण, so you can say it in your voice. So you don't have to read it. You can say satyam va, like that. सत्यं वा? आम्, परन्तु अन्यदेकं कार्यं सूचयामि। किन्तु तत् गुरो? वदामि, सावधानं शृण्वन्तु। पार्श्वस्थे ग्रामे अद्य रथोत्सवः प्रचलति। भवन्तः सर्वे तत्र गत्वा रथोत्सवं दृष्ट्वा सायंकाले प्रत्यागच्छन्तु। अहो भाग्यम्, अहं महान् सन्तोषः। वयं सर्वे इदानीम् एव गच्छामः। परन्तु बहु जागरूकतया गन्तव्यम्, यतः अहं भवतां बुद्धिमतां जानामि। एकनिमिषं, चतुर्थः श्रवण महोदय भवान् स्वीकरोतु। चतुर्थः शिष्यः। ओके। वयं बहु जागरूकाः भवामः गुरो। You'll be careful. Yeah. भवतु, सर्वे मिलित्वा एव गच्छन्तु। पञ्चमः राहुल महोदय। तथैव अस्तु गुरो। तथापि एतेषां मन्दमतीनां विषये इतोपि मम विश्वासः नास्ति, अतः एवं करोमि। सर्वे पङ्क्तिरूपेण तिष्ठन्तु। 1 2 3 4 5 6 7 8 9 10। पश्यन्तु, भवन्तः 10 जनाः सन्ति। मध्ये मध्ये परिशीलयन्तु, सर्वे आगताः वा, कोऽपि च्युतः वा इति। षष्ठः मालती महोदय। अवश्यं परिशीलयामः गुरो, वयं गच्छामः। शुभं भवतु।
गुरुः गच्छति, शिष्याः सन्तोषेण नृत्यन्तः अन्यस्यां दिशि गच्छन्ति. So they go in different directions. द्वितीयं दृश्यम्. प्रथमं रुचिता महोदय एव स्वीकरोतु. सर्वे अहं स्वीकरोमि. द्वितीय राहुल महोदय, तृतीय श्रवण महोदय, चतुर्थः मालती महोदय. भो सर्वे शीघ्रं गच्छन्तु, नो चेत् विलम्बः भवति. आगताः भोः, आगताः. वयं सर्वेपि स्मः किल? आम् स्मः. कः संशयः? श्रवण महोदय. नो चेत् काव्य महोदय तृतीय स्वीकरोतु. परन्तु मित्राणि, वयम् इदानीमेव एकां नदीं तीर्त्वा अग्रे आगतवन्तः. तत्र सर्वेपि नदीं तीर्णवन्तः वा इति मम संशयः. ममापि सः एव संशयः. अतः एव गुरु उक्तवान् अस्ति, मध्ये मध्ये सर्वे सन्ति वा इति परिशीलयन्तु इति. पञ्चमः रुचिता महोदय. सत्यं, 10 जनाः अपि स्मः वा इति इदानीम् एव परिशीलयामः. मित्राणि, भवन्तः सर्वे पङ्क्तिरूपेण तिष्ठन्तु, अहं गणयामि. हा, वदतु महोदय. 1 2. इदानीं गणयामि. 1 2 3 4 5 6 7 8 9 10. He forgot to count himself. Okay. प्रथमः रुचिता महोदय. सत्यं खलु? दशमः कुत्र गतः? भोः, भवान् गणानां सम्यक् न जानाति. आगच्छतु, अहं गणयामि. 1 2 3 4 5 6 7 8 9. सत्यमेव खलु? 9 जनाः एव सन्ति. तर्हि दर्शमः कः? सा कुत्र गतः? पञ्चमः मालती महोदय स्वीकरोतु. अत्र एव स्यात्, एतेषु एव स्यात्, एतेषु दशमकः. अहं पत्रिकाः स्वीकरोमि. भो, कः कोलाहलः? का समस्या भवताम्? पञ्चमः काव्य महोदय. नहीं, पश्यतु, अहमेव गणयित्वा दर्शयामि. कुत्र एकनिमिषं. पञ्चमः. नहीं, अत्र. ओहो, भोः गुरोः आदेशानुगुणं वयं 10 जनाः रथोत्सवार्थं प्रस्थिताः. इदानीं पश्यामः, 9 जना एव स्मः. आहन्त स्वागतम्. कथम् एवं वदति एषः? मनसा एव सर्वान् गणयति प्रकाशम्. भोः, सर्वे सन्ति खलु? नहीं, पश्यतु, अहमेव गणयित्वा दर्शयामि. 1 2 3 4 5 6 7 8 9. पश्यतु, 9 जनाः एव स्मः. दशमः कुत्र गतः? मित्र, भवान् एव दशमः, यः दशमस्य अन्वेषणं करोति. सर्वे निष्कम्पाः तिष्ठन्ति. निरूपकः नेपथ्ये वदति. Who wants to be Nirupakah? Nepathe is behind the curtain. Kavya.
मित्राणि एषः एव लोकस्य व्यवहारः एवमेव वयम् आत्मनः अन्वेषणं कुर्वन्तः भवामः विषयः देहः इन्द्रियाणि प्राणाः मनः बुद्धिः अहङ्कारः चित्तम् अज्ञानम् इत्येतेषु अन्यतमः एव आत्मा स्यात् इति चिन्तयन्तः वयं तत्र एव तस्य अन्वेषणं कुर्मः परन्तु वयं न जानीमः यत् यः अन्वेषणं करोति सः एव आत्मा सः एव परमं ब्रह्म कटाक्षेपः। अस्तु, अत्रैव स्थापयामः। अग्रिमशनिवासरे पुनर्मिलामः। राम राम। महोदय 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 अहं टुडे इस् अद्य राइट अद्य अहं पतञ्जलि योगसूत्र एकः पतञ्जलि योगसूत्र प्रदर्शयतु महोदय। पीपीटी अस्ति वा अथवा कथं वक्तुम् इच्छति? अहं केवलं वक्तुम् इच्छति? केवलं अस्तु अस्तु। ओके, पतञ्जलि योगसूत्रः 4 पार्ट्स्, चतुर्विभागः अस्ति। प्रथमविभागः समाधिपादः। समाधिपादः इति अर्थं सम आदि। सम मीन्स् equal, adi means mind. So sama adi, it's a sama adi, how to bring the equality in our mind. That is the first chapter of this. In that I will just tell 2 sutras. The first one is atha yoganusasanam. Atha yoganusasanam is the first one. Pradhama sutraha. Yoga sadhana, how now adya aham now means aduna yoga sutrani, how to start. We are starting the yoga sutras. Karaniyam iti. Karaniyam iti atha yoganusasanam. Otherwise I will do one thing, Varun Mahodaya. Maybe it is not good if I try to learn and then explain in Sanskrit itself. It is difficult to understand. Sutra itself is in a Sanskrit, and I will explain it in any of the language. Okay, Mahodaya. And next time, if you can confirm, I will add you in the Karya Suchi itself, and I will add it in PPT. So just tell me which sutras you want to cover. We will ensure that is added. That way, people who are visual learners also know they can see it on the slide. I will come up with the PPT then. No worries. I will create the PPT and will. I have it. I will just share it. I need to find out somewhere. First sutra is Atha Yoganusasanam. It means now we are starting and trying to learn the yoga, which is it is foundation and setting the tone for the discourse kind of thing. Atha Yoganusasanam. Second sutra is Yoga Chitta Vritti Nirodha. Yoga Chitta Vritti Nirodha means yoga means controlling the mind, all the fluctuations of the mind, or chitta vrittis, or fluctuations of the mind. How to control the chitta vrittis, all the fluctuations of the mind. So these are the 2 sutras, and we will increase the number of sutras as we involve into each sutra in deep. I believe Kavya Mahodaya must be familiar with this subject. Because of naturopathy and her. Yeah. I think so. आमां किञ्चित् जानामि. सा बहु विषयानि जानन्ति. अहमपि नास्ति. अस्तु, अत्रैव स्थापयामः वा? काव्य महोदया तव सखी न कदापि न आगतवती.
अहम् एकवारम् आगतवती। एकवारम् आगतवती वा? अस्तु, पुनर्मिलामः। पुनर्मिलामः। शुभरात्रि। पुनर्मिलामः। शुभरात्रि, शुभ राखी पौर्णमी। शुभ राखी, शुभ पौर्णमी, उपाकर्मा अपि। बाय।